शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। ॐ श्री शिवसहस्रनाम स्तोत्रम्। वासुदेव उवाच। ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलि प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्युरुवाच। ब्रह्मप्रोक्तैर्ऋषिप्रोक्तैर्वेदवेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्मं ब्रह्म प्रोक्तैः सनातनम् वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम। वरयैनं भवं देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद् ब्रह्म सनातनम्। न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमान्तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्न्येन माधव। किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात्तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातस्तुतो वै स तदा मया। अनादिनिधनस्याहं जगद्योनेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना। दशनाम सहस्राणि यान्याह प्रपितामहः तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतम्। गिरैसारं यथा हेम पुष्पसारं यथा मधु घृतात्सारं यथा मण्डं तथैतत्सारमुद्धृतम्। सर्वपापापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धया नास्तिकाय च। नाश्रद्धधानरूपाय नास्तिकायाजितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम् स कृष्ण नरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्। यं जात्वा यन्तकालेऽपि गच्छेत परमां गतिम् पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत्। तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः। ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डीपुरा प्रापत्तेन तण्डीकृतोऽभवत्। स्वर्गाच्चैवात्र भूलोकं तण्डिना ह्यवतारितः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। निगदिष्ये महाबाहोस्तवानामुत्तमं स्तवम्। ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम्। तेजसामपि यत्तेजस्तपसामपि यत्तपः। शान्तिनामपि यः शान्तिर्द्युतीनामपि या द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धीः। देवनामपि यो देवो ऋषीणामपि यः ऋषिः। यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः। रुद्राणामपि यो रुद्रप्रभा प्रभवतामपि। योगिनामपि यो योगी कारणानां च कारणम्। यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामिततेजसः। अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु। यच्छ्रुत्वा मनुजा व्याघ्रः सर्वान् कामानवाप्यसि। ॐ स्थिरस्थानुर्प्रभुर्भीमप्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वसर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरीश हरिणाक्षश्च सर्वभूतहरः प्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खेचरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः। पवित्रं च महांशैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः। सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः। चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः। आत्रिरत्या नमस्कर्ता मृगबाणार्पणो नगः। महातपा घोरतपा अदीनो दीनसाधकः। संवत्सरकरो मन्त्रं प्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः। विश्वरूपस्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपतिर्दिग्वासा काम एव च। मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः। कमण्डलुधरो धन्वी बाणहस्तः कपालवान्। अशनीशतग्नी खड्गी पट्टशी चायुधी महान्। स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः। उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च। शृगालरूपसिद्धार्थो मुण्ड सर्वशुभङ्करः। अजश्च बहुरूपश्च गङ्गाधारी कपर्द्यपि। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः। त्रिजटश्चीरवासाश्च रुद्रसेनापतिर्विभुः। अहश्चरो नक्तञ्चरस्तिग्ममन्यु सुवर्चसः। गजहा दैत्यहा कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः। कालयोगी महानादः सर्वकामश्चतुष्पथः। निशाचरः प्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधरः स्वर्भानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। घोरो महातपापाशो नित्यो निर्हो निरालयः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः। अधर्षणो धर्षणात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्थो जितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृष्कर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः। तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित्। विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः। हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली। वैष्णवी प्रणवी ताली खेली कालकटङ्कटः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः। प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः। विमोचनः सुसरणो हिरण्यकवचोद्भवः। मेघजो बलचारी च महीचारी श्रुतस्तथा। सर्वतूर्यनिनादी च सर्ववाद्यपरिग्रहः। व्याळरूपो गुहावासी ग्रहमाली तरङ्गवित्। त्रिदशत्कालधृक्कर्म सर्वबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधिः शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासा वासवोमरः। हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः। सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहली सर्वकामदः। सर्वकालप्रसादश्च सुबलो बलरूपधृत्। सर्वकामवरश्चैव सर्वदः सर्वतोमुखः। आकाशनिर्विरूपश्च निपातो ह्यवशः खगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मि सुवर्चसी। वसुवेगो महावेगो मनोवेगो निशाचरः। सर्ववासी श्रियावासी उपदेशकरोकरः। मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः। पक्षी च पक्षिरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मदनः कामो यश्वत्थोऽर्थकरो यशः। वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः। सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम्पतिः। वज्रहस्तश्च विष्कम्भी च मुस्तम्भन एव च। वृत्तावृत्तकरस्तालो मधर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकवृत्। निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च। लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता आज्ञात्मानुगतो बलः। इतिहासः सकल्पश्च गौतमोऽथ निशाकरः। दम्भो यदम्भो वैदम्भो वश्यो वशकरः कलिः। लोककर्ता पशुपतिर्महाकर्ता यनौषधः। अक्षरं परमं ब्रह्म बलवान् चक्र एव च। नीतिर्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित्। वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः। अग्निर्ज्वालो महाज्वालो अतिधूम्रो हुतो हविः। वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः। नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनाम्। महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महाशश्च महाहनुः। महानासो महाकम्बुर्महाग्रीवश्मशानभाक्। महावक्षा महोरस्को यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्ठश्च महामायपयोनिधिः। महादन्तो महाद्रंष्टो महाजिह्वो महामुखः। महानखो महारोमा महाकेशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकरो वृक्षकेतुरणलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षसामस्य ऋक्सहस्रामिते क्षणः। यजुपादभुजो गुह्यप्रकाशो जङ्गमस्तथा। अमोघार्थप्रसादश्च अभिगम्य सुदर्शनः। उपकारप्रियः सर्वः कनकः काञ्चनच्छविः। नाभिर्नन्दिकरो भावः पुष्करस्थपतिस्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः। विशालशाखस्ताम्रोष्टो यमुञ्जालः सुनिश्चलः। कपिलः कपिशः शुक्ल आयुश्चैव परोपरः। गन्धर्वो यदितिस्ताक्ष्यः सुविज्ञेय सुशारदः। परश्वद्धायुधो देव अनुकारी सुबान्धवः। तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारिः स कामारिर्महादंशो महायुधः। बहुधा निन्दितः शर्वः शङ्करः शङ्करोधनः। अमरेशो महादेवो विश्वदेवः सुरारिहा। अहिर्बन्ध्यो नीलाभश्च चेकितानो हविस्तथा। अजैकपा च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्वनस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांशोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमविद्गिरिसंशयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिर्रहो रात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनप्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहपालप्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुच्चरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समान्मायो समान्मायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागहनो वदः न्यायनिर्वहणोपादः पण्डितो ह्यचलोपमः बहुमालो महामालः शचीहरसुलोचनः विस्तारो लवनः कूपस्त्रियुगः सफलोदयः त्रिनेत्रविषन्नाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गसुमुखः शरसर्वायुधः सहः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थान सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालकरस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः। हर्यक्षककुभो वज्रो शतजिह्वः सहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत्। पवित्रं त्रिककुण्मन्त्रः कनिष्ठः कृष्णपिङ्गलः। ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्म ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयम्भुवः। ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः। चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः। कर्णिकारं महास्रग्वी नीलमौलिपिनाकधृत्। उमापतिरुमाकान्तो जानवी दृगुमाधवः। वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः। प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। सर्वपार्श्वं मुखस्त्र्यक्षो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवसान् सवितामृतः। व्यासः सर्गसुसङ्क्षेपो विस्तरः पर्ययो नरः। ऋतु संवत्सरो मासः पक्षः सङ्ख्या समापनः। कला काष्ठालवा मात्रा मुहूर्ताः क्षपाषणाः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः। सदसव्यक्तमव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। निर्वाणलादनश्चैव ब्रह्मलोकः परागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवातिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। अद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः। गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रूराजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थः सिद्धभूतार्थो चिन्त्य सत्यव्रतः शुचिः। व्रताधिपः परब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। यथा प्रधानं भगवान्निति भक्त्या स्तुतो मया। यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः।